श्रीगुरुभ्यो नमः श्रीसीतारामाभ्यां नमः श्रीमद्वाल्मीकिरामायणान्तर्गत बालकाण्डे अथ तृतीयसर्गः संक्षिप्ता रामकथा पारायणं करणीयम् श्रुत्वा वस्तु समग्रं तत् धर्मात्मा धर्मसंहितं व्यक्तमन्वेषते भूयः यद्वृत्तं तस्य धीमतः उपस्पृश्योदकं सम्यक् मुनिः स्थित्वा कृताञ्जलिः प्राचीनाग्रेषु दर्भेषु धर्मेणान्वेषते गतिम् रामलक्ष्मणसीताभिः राज्ञादशरथेन च सभार्येण स यत्प्राप्तं तत्र तत्त्वतः हसितं भाषितं चैव गतिर्यायच्च चेष्टितं तत्सर्वं सर्वं धर्मवीर्येण यथावत् सम्प्रपश्यति स्त्रीतृतीयेन च तथा यत्प्राप्तं चरतावने सत्यसन्धेन रामेण तत्सर्वं चान्ववैक्षितम् ततः पश्यति धर्मात्मा तत्सर्वं योगमास्थितः पुरा यत्तत्र निर्वृत्तं पाणावामलकं यथा तत्सर्वं तत्त्वतो दृष्ट्वा धर्मेण समःद्युतिः अभिरामस्य रामस्य चरितं कर्तुमुद्यतः कामार्थगुणसंयुक्तम् धर्मार्थगुणविस्तरं समुद्रमिव रत्नाढ्यं सर्वश्रुतिमनोहरम् संयथा कथितं पूर्वं नारदेन महर्षिणा रघुवंशस्य चरितं चकारभगवान् ऋषिः जन्म रामस्य सुमहत् वीर्यं सर्वानुकूलताम् लोकस्य प्रियतां क्षान्तिं सौम्यतां सत्यशीलताम् नानाचित्रकथाश्चान्याः विश्वामित्रसमागमे जानक्याश्च विवाहं च धनुषश्च विभेदनं रामरामविवादं च गुणान्दास तथाभिषेकं रामस्य कैकेयादुष्टभावताम् विघातं चाभिषेकस्य राघवस्य विवासनं राज्ञः शोकविलापं च चा, परलोकस्य चाश्रयं प्रकृतीनां विषादं च प्रकृतीनां विसर्जनं निषादाधिपसंवादम् तोपावर्तनं तथा गङ्गायाश्चापि संतारं भरद्वाजस्य दर्शनं भरद्वाजाभ्यनुज्ञानात् चित्रकूटस्य दर्शनं वास्तुकर्मनिवेशं च भरतागमनं तथा प्रसादनं च रामस्य पितुश्च सलिलक्रियाम् पादुकाग्र्याभिषेकं च नन्दिग्रामनिवासनं दण्डकारण्यगमनं विराधस्य वधं तथा दर्शनं सरभङ्गस्य सुतीक्ष्णेन समागमम् अनसूया सहास्यामप्यङ्गरागस्य चार्पणम् दर्शनं सरभङ्गस्य सुतीक्ष्णेन समागमम् अनसूया स्यामप्यङ्गरागस्य चार्पणम् अगस्त्यदर्शनं चैव जटायोरभिसङ्गमं पञ्चवत्याश्च गमनं शूर्पणख्याश्च दर्शनं शूर्पणख्याश्च संवादम् विरूपकरणं तथा वधं करत्रिशिरसोः उत्थानं रावणस्य च मारीचस्य वधं चैव वैदेह्याहरणं तथा राघवस्य विलापं च गृध्रराजनिबर्हणं कबन्धदर्शनं चैव पम्पायाश्चापि दर्शनम् सबर्यादर्शनं चैव हनुमद्दर्शनं तथा विलापं चैव पम्पायां राघवस्य महात्मनः ऋष्यमोकस्य गमनं सुग्रीवेण समागमं प्रत्ययोत्पादनं सख्यं वालिसुग्रीवविग्रहं वालिप्रमथनं चैव सुग्रीवप्रतिपादनं ताराविलापं समयं वर्षरात्रनिवासनम् कोपं राघवसिंहस्य बलानामुपसङ्ग्रहं दिशः प्रस्थापनं चैव पृथिव्याश्च निवेदनम् अङ्गुलीयकदानं च वृक्षस्य बिलदर्शनम् प्रायोपवेशनं चैव सम्पातेश्चापि दर्शनम् पर्वतारोहणं चैव सागरस्य च लङ्घनं समुद्रवचनाच्च मैनाकस्य च दर्शनम् राक्षसीतर्जनं चैव छायाग्राहस्य दर्शनं सिंहिकायाश्च निधनम् लङ्कामलयदर्शनं रात्रौ लङ्काप्रवेशं च एकस्यापि विचिन्तनम् आपानभूमिगमनम् अवरोधस्य दर्शनं दर्शनं रावणस्यापि पुष्पकस्य च दर्शनम् अशोकवनिकायानं सीतायाश्चापि दर्शनम् अभिज्ञानप्रदानं च चा, सीतायाश्चापि भाषणम् राक्षसीतर्जनं चैव त्रिजटास्वप्नदर्शनं मणिप्रदानं सीतायाः वृक्षभङ्गं तथैव च राक्षसीविद्रवं चैव किङ्कराणां पञ्चसेनाग्र्यनिधनं सप्तमन्त्रिनिबर्हणं तथाक्षस्यापि निधनं तोरणस्य विभञ्जनम् ग्रहणं वायुसूनोश्च लङ्कादाहाभिगर्जनं प्रतिप्लवनमेवाथा मधूनां हरणं तथा, तथा राघवाश्वासनं चैवा निर्यातनं तथा सङ्गमं च समुद्रेण नलसेतोश्च बन्धनं प्रतारं च समुद्रस्य रात्रौ लङ्कावरोधनम् विभीषणेन संसर्गं वधोपायनिवेदनं कुम्भकर्णस्य निधनं मेघनादनिबर्हणम् रावणस्य विनाशं च सीतावाप्तिमरेः पुरे विभीषणाभिषेकं च पुष्पकस्य च दर्शनम् अयोध्यायाश्च गमनं भरतेन समागमं रामाभिषेकाभ्युदयं सर्वसैन्यविसर्जनम् स्वराष्ट्ररञ्जनं चैव वैदेह्याश्च विसज्जनम् अनागतं च यत्किञ्चित् रामस्य वसुधातले तच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः इत्यार्षे श्रीमत् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे तृतीयसर्गः सम्पूर्णं सर्वेभ्यः शुभम भवतु स्वास्ति